अस्तु वदतु। बालिका अस्ति। बालिका सन्ति। उत्तमम्। पुस्तकम् अस्ति। पुस्तकानि सन्ति। वृक्षः अस्ति। वृक्षाः सन्ति। लेखनी अस्ति। लेखन्यः सन्ति। पत्रिका अस्ति। पत्रिकाः सन्ति। घटी अस्ति। घट्यः सन्ति। उत्तमम्। साधु साधु। कृष्ण उत्तिष्ठतु। सः छात्रः, ते छात्राः। सः छात्रः, ते छात्राः। सः पुरुषः, ते पुरुषाः। सः कः? सः पुरुषः। ते के? ते पुरुषाः। कः पुरुषः? सः पुरुषः। हस्तं दर्शयन्तु। सः कः? सः पुरुषः। कः पुरुषः? सः पुरुषः। ते पुरुषाः। ते के? ते पुरुषाः। के पुरुषाः? ते पुरुषाः। के पुरुषाः? ते पुरुषाः। अक्षता उत्तिष्ठतु। बालिका, बालिकाः। सा बालिका, ताः बालिकाः। सा पेटिका, ताः पेटिकाः। सा का? सा पेटिका। ताः काः? ताः पेटिकाः। का पेटिका? सा पेटिका। सर्वे हस्तं दर्शयन्तु। का पेटिका? सा पेटिका। काः पेटिकाः? ताः पेटिकाः। उत्तमम्। तत् चित्रम्, तत् चित्रम्, तानि चित्राणि, तानि चित्राणि। तत् किम्? तत् चित्रम्। तानि कानि? तानि चित्राणि। समीचीनम्। ते वृक्षाः, एते छात्राः। एते वृक्षाः, ते छात्राः। एते के? ते वृक्षाः। एते के? ते वृक्षाः। उत्तमम्। अब तक आप लोग तत् एवं एतत् शब्दों के बहुवचन रूप जान गए होंगे। जब हम दूर स्थित किसी पुरुष अथवा पुल्लिंग शब्दों को निर्देशित करते हैं तब हम ते शब्द का प्रयोग करेंगे, जैसे ते वृक्षाः। इसी प्रकार समीप स्थित पुरुषों तथा पुल्लिंग शब्दों के लिए हम एते शब्द का प्रयोग करेंगे, जैसे एते छात्राः, ताः घट्यः। एताः बालिकाः। एताः घट्यः, ताः बालिकाः। एताः घट्यः, ताः बालिकाः। एताः काः? ताः घट्यः। काः घट्यः? ताः घट्यः। एताः काः? ताः घट्यः। बहु समीचीनम्। इसी प्रकार दूर स्थित महिलाओं तथा स्त्रीलिंग शब्दों के लिए हम ताह शब्द का प्रयोग करेंगे तथा समीप स्थित महिलाओं तथा स्त्रीलिंग शब्दों के लिए हम एताह शब्द का प्रयोग करेंगे, जैसे ताः घट्यः।
एताः बालिकाः। इसी प्रकार दूर स्थित वस्तुओं तथा नपुंसक लिंग शब्दों के लिए तानी तथा समीप स्थित वस्तुओं तथा नपुंसक लिंग शब्दों के लिए ये तानी शब्द का प्रयोग करेंगे। जैसे तानि फलानि, एतानि पुस्तकानि। तानि पुस्तकानि, एतानि फलानि, एतानि फलानि, एतानि कानि? तानि फलानि, एतानि कानि? तानि फलानि। साधु साधु। भवान् बालकः, भवन्तः बालकाः, भवती बालिका, भवत्यः बालिकाः। अहं भारतीया, वयं भारतीयाः। वयं के? वयं भारतीयाः, वयं के? वयं भारतीयाः। अहं देशभक्ता, वयं के? वयं देशभक्ताः, वयं के? वयं देशभक्ताः। भवन्तः बालकाः, भवन्तः के? वयं बालकाः, भवन्तः के? वयं बालकाः। भवत्यः बालिकाः, भवत्यः काः? वयं बालिकाः, भवत्यः काः? वयं बालिकाः। समीचीनम्। भवान् भवन्तः, भवती भवत्यः, अहं वयम्। इन शब्दों का अर्थ आप लोग जान ही चुके होंगे। अहम् एकवचनं वदामि, भवन्तः बहुवचनं वदन्तु। एकम् अभ्यासं कुर्मः। अहं भारतीया, भवन्तः के? वयं भारतीयाः, अहं देशभक्ता, वयं देशभक्ताः। अहं राष्ट्रभक्ता, वयं राष्ट्रभक्ताः। अहं चतुरा, वयं चतुराः, अहं मूर्खा। वयं मूर्खाः। वयम् इदानीम् एकं सुभाषितं शृणुमः। नाभिषेको न संस्कारः सिंहस्य क्रियते वने विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता नाभिषेको न संस्कारः सिंहस्य क्रियते वने विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता स्वयमेव मृगेन्द्रता स्वयमेव मृगेन्द्रता स्वयमेव मृगेन्द्रता। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवमस्ति। सिंहः वनराजः इति प्रसिद्धः, किन्तु तस्य कोऽपि अभिषेकं न करोति, कमपि संस्कारं न ददाति। तथापि सः वनराजः। कथं? सः स्वसामर्थ्येन एव स्वप्रयत्नेन एव वनस्य आधिपत्यं प्राप्नोति। एवमेव सामर्थ्यवान् पुरुषः स्वस्य प्रयत्नेन एव अत्युन्नतं पदं प्राप्तुं शक्नोति। इस सुभाषित का अर्थ बहुत ही मनोरम तथा शिक्षाप्रद है। सुभाषितकार यहाँ हम सबसे कहते हैं कि
वन में सिंह का न तो कोई राज्याभिषेक करता है और न ही उसे कोई सजाता है, धजाता है, उसका संस्कार करता है। फिर भी वह अपने केवल सामर्थ्यों के बल पर ही बिना किसी सहायता के वन का राजा कहलाता है, वनराज कहलाता है। ठीक उसी प्रकार सामर्थ्यवान मनुष्य भी अपने प्रयत्नों के बल पर, अपने प्रयासों के बल पर बिना किसी सहायता के ही उच्च पदों को आसीन होता है, श्रेष्ठ पदों को प्राप्त करता है। वयम इदानीम अति सरलां रम्यां कथां शृणुमः। एकां कथां वदामि। कश्चन वृद्धः अस्ति। सः बहु निःशक्तः। तस्य शक्तिः नास्ति, जीर्णं शरीरम् अस्ति, चलितुं न शक्नोति। सः बुभुक्षितः अस्ति। सः एकं वनं गच्छति। वने सर्वत्र भ्रमणं करोति। खादितुं किमपि लभ्यते वा इति सर्वत्र भ्रमणं करोति। सः एकं वृक्षसमीपं गच्छति। वृक्षं पश्यति, उत्तमानि फलानि सन्ति, किन्तु फलानि उपरि सन्ति। सः वृद्धः चिन्तयति, फलानि उपरि सन्ति, अहं निःशक्तः अस्मि, कथं प्राप्नोमि, किं करोमि इति चिन्तयति। वृक्षः उन्नतः अस्ति, अहं निःशक्तः अस्मि, आरोहणं कर्तुं न शक्नोमि, किं करोमि, कथं फलं प्राप्नोमि इति चिन्तयति। वृक्षस्य उपरि वानराः सन्ति। वृद्धः एकम् उपायं करोति। एकं शिलाखण्डं स्वीकरोति, शिलाखण्डम् उपरि क्षिपति। वानराः कुपिताः भवन्ति, फलानि अधः क्षिपन्ति। वृद्धः सन्तोषेण फलं सर्वं खादति, बहु सन्तुष्टः भवति। कथायाः अर्थं ज्ञातवन्तः? धन्यवादः। नमो नमः।